आरम्भं करोतु महोदय। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म करिष्यामि सिद्धिर्भवतु मे सदा। सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। श्री गुरुभ्यो नमः। हरिः ओम्। महोदय भवान् म्यूट् मध्ये अस्ति इति मन्ये। किमपि न श्रूयते। क्षम्यताम्। अस्तु, वयम् एतावत्पर्यन्तं द्विगुसमासः, द्वन्द्वसमासः, बहुव्रीहिसमासः इति अधीतवन्तः। इदानीं तत्पुरुषसमासस्य विषये किञ्चित् ज्ञानं प्राप्नुमः। कोऽपि स्मरति वा समासानां प्रभेदाः के इति? उत्तरपद प्राधान्यं पूर्वपद कुत्र प्राधान्यम्। अस्ति उत्तरपदस्य प्राधान्यं? कुत्र कुत्र अस्ति? कस्मिन् समासे? द्विगुसमासे। सत्यं, द्विगुसमासे अस्ति। द्विगुसमासः अपि तत्पुरुषसमासस्य एकः प्रभेदः। हा, यत्र उत्तरपदस्य प्राधान्यम् अस्ति सः प्रायेण तत्पुरुषसमासः। हा, द्वन्द्वसमासे किं भवति? उभयोः पदयोः अपि प्रामुख्यं भवति। उभयपदयोः प्राधान्यम् अस्ति। उभयपदप्राधान्यम् अस्ति। बहुव्रीहौ किं भवति? अन्यपदस्य प्राधान्यम् अस्ति। अन्यपदस्य प्राधान्यम्। अन्यपदस्य पूर्वपदस्य प्राधान्यं कुत्र भवति? अव्ययीभावे अस्ति। अव्ययीभावसमासे भवति। एतत् वयम् इतः पूर्वं संक्षिप्तरूपेण दृष्टवन्तः। अव्ययीभावः तत्पुरुषः, बहुव्रीहिः द्वन्द्वः। बहुव्रीहिः द्वन्द्वः वयं समाप्तं कुर्मः। अद्य वयं तत्पुरुषं पठामः। तत्पुरुषे अपि पुनः चतुर्धा प्रभेदाः सन्ति। सामान्यतत्पुरुषः, कर्मधारयः, द्विगुः, नैप्रवृतयः। अत्र वयं द्विगुसमासं समाप्तवन्तः। अद्य सामान्यतत्पुरुषः तत्पुरुषस्य विषये किञ्चित् ज्ञानं प्राप्नुमः। यथा सर्वेभ्यः उक्तम्, उत्तरपदार्थस्य प्राधान्यं यत्र भवति सः प्रायेण तत्पुरुषसमासः। द्विगुसमासः अपि तत्पुरुषसमासस्य एकः प्रभेदः। अत्र द्विगुसमासे अपि उत्तरपदार्थस्य प्राधान्यम् अस्ति। यथा वयं दृष्टवन्तः, बहुव्रीहिसमासे समासे अन्यपदार्थस्य प्राधान्यम् अस्ति। उभयपदं प्राधान्यं द्वन्द्वे अस्ति। रामलक्ष्मणौ वनं गच्छतः। पूर्वपदस्य प्राधान्यम् अव्ययीभावे अस्ति। वयं एषः समासस्य विषये अन्ते पश्यामः।
अन्यपदम् इत्युक्ते अपि किम् अस्ति इति वयं गत कक्षायां दृष्टवन्तः। दशरथपुत्रः रामं वनं गतवान्। अत्र दशरथपुत्रः इत्यत्र रामः इति पदः नास्ति, परन्तु अत्र दशरथस्य प्राधान्यं नास्ति, पुत्रस्य प्राधान्यम् अस्ति। अतः एतत् पदं बहुव्रीहि समासः नास्ति। अत्र उत्तरपदस्य प्राधान्यमस्ति। पुत्रः पुत्रः वनं गतवान्, अतः एतत् तत्पुरुषसमासस्य उदाहरणम्। एतत् वयं गतसप्ताहे दृष्टवन्तः। एतावत्पर्यन्तं वयं यत्किमपि पठितवन्तः तस्य विषये प्रश्नाः सन्ति वा, सन्देहाः सन्ति वा? अस्माकं गृहकार्ये गतगृहकार्ये तस्य विषये वयं कक्षायाः अन्ते चर्चयामः। भवतु महोदय। चैत्र महोदय, भवती पठतु कृपया। तत्पुरुषसमासः प्रायः उत्तरपदार्थप्रधानः तत्पुरुषः। प्रायः उत्तरपदार्थस्य प्राधान्यं भवति। यत्र कुत्रापि एवं भवति, सः प्रायः तत्पुरुषसमासः। आम्। तत्पुरुषः चतुर्था, सामान्यः सप्तधा। सामान्यः प्रथमः प्रभेदः अस्ति, सामान्यतत्पुरुषः। अत्रापि पुनः सप्त प्रभेदाः सन्ति। आम्। प्रथमा तत्पुरुषः एकदेशी समासः। अत्र अस्तु, अग्रे एकदेशी इत्युक्ते किम् इति अहम् अग्रे वदामि। वदतु, पठतु। द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः, पंचमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषः। तदनन्तरं कर्मधारयः द्विगुः नै प्रभृतयः। नै प्रभृतयः इत्युक्ते आरम्भे किम् अस्ति इति। नै इति पदम् आरम्भे अस्ति। वयं बहुव्रीहिसमासे अपि नै बहुव्रीहि इति दृष्टवन्तः किल। न विद्यते बलं यस्य सः अबलः इति। तत्पुरुषे अपि नै इति आरम्भे अस्ति। कानिचन उदाहरणानि सन्ति। तस्य प्रभेदः नै प्रभृतयः। प्रभृतयः इत्युक्ते आरम्भे यत्किमपि पदमस्ति तत् आरम्भम् इत्यर्थः। प्रभृतिः इत्युक्ते आरम्भः। द्विगुः वयं दृष्टवन्तः। कर्मधारयः अतिसुलभम् अस्ति। बहुव्रीहिसमासं कर्मधारयसमासस्य बहु किं वदामि, सिमिलारिटीस् बहूनि सन्ति। अग्रे अग्रे पश्यामः। कर्मधारयः सुलभम् अस्ति बहुव्रीहिसमासस्य अपेक्षया। ये बहुव्रीहिसमासं पठितवन्तः तेषां कृते कर्मधारयः अत्यन्तं सुलभं भवति। अग्रे अग्रे पश्यामः। अद्य तु सामान्यतत्पुरुषस्य अध्ययनं कुर्मः। प्रश्नाः सन्ति वा अत्र? अस्तु, पठतु महोदय। सामान्य तत्पुरुष समासः। बालिका अर्धफलम् एव खादितवती। अर्धफलम् एव खादितवती। अत्र अर्धफलम् इत्यस्य अर्थं किम्? फलस्य
अर्धभागम् फलस्य अर्धभागम् आ उत्तमम्। तस्य विग्रहवाक्यमपि एवमेव अस्ति। अर्धफलम् इत्युक्ते अर्धं फलस्य, अर्धं फलस्य इति प्रथमा तत्पुरुषस्य उदाहरणम् अस्ति। मधुमती महोदय। विद्यालयात् गृहतः छात्रः सुप्तवान्। पुनः पठतु द्वितीयं पदम्। गृहगतः आ, छात्रः सुप्तवान्। आ, गृहगतः अर्थं किम् अस्ति प्रायः? आम्, गृहं गृहं छात्र यस्य सः छात्रः गृहं गतवान्। गृहं गतवान्, तदनन्तरं सुप्तवान्। गृहगतः। गृहगतः इत्यस्य विग्रहवाक्यम् अस्ति गृहं गतः। गृहं गतः। अत्र गृहम् इति द्वितीया विभक्तौ अस्ति। द्वितीया तत्पुरुषस्य उदाहरणम् अस्ति। स्मरन्तु, गत प्राप्त पदानि प्रायेण द्वितीया विभक्तौ भवन्ति साधारणतया। रामु महोदय। क्षम्यतां भानुमहोदय, एकः प्रश्नः अस्ति अत्र। बालिका अर्धफलम् एव खादितवती इति अस्ति। अत्र अर्धफलं द्वितीया विभक्त्याम् अस्ति खलु? सत्यम्। प्रथमा तत्पुरुषः कथमिति न अवगतम्। वदिष्यामि। किञ्चित् प्रथमा तत्पुरुषः किञ्चित् भिन्नम् अस्ति। एकक्षणं तिष्ठतु, वदिष्यामि, वक्ष्यामि। अस्तु महोदय। रामु महोदय। पङ्गलुषं जलं मा पिब। पङ्गकलुषं जलं मा पिब। अर्थं किम् अस्ति तत्र? अर्थः कः? जलं अयोग्यमस्ति पिब। पानार्थम् अयोग्यमस्ति। किमर्थम् अयोग्यमस्ति? पङ्गार्थं। पङ्गमिश्रितं। पङ्कं मिश्रितम् अस्ति, अतः जलं कलुषितम् अस्ति। केन कलुषितं भवति? पङ्केन पङ्केन कलुषितम् अस्ति, अतः पङ्ककलुषं जलम् इति तस्य अर्थः। पङ्ककलुषं। महोदय पङ्क इति पदस्य अर्थः कः? कोऽपि वदतु, कोऽपि प्रयत्नं करोतु। मड्। सिकतमेव, सिकतं यत् सत्यं। पङ्कजः, पङ्कजा, वयं पूर्वस्यां कक्षायां दृष्टवन्तः। मड्, पङ्कजा इत्युक्ते born out of mud, the lotus. Or even slush, born out of slush. सत्यं, सत्यं। पङ्ककलुषम् इत्यस्य विग्रहवाक्यमस्ति पङ्केन कलुषं। तृतीया तत्पुरुषस्य उदाहरणम् अस्ति। रामनारायण। निदानप्रयाणं सर्वहितं भवति। निदानप्रयाणं सर्वेभ्यः हितं भवति। सर्वेभ्यः हितं, सर्वहितं, सर्वेभ्यः हितं। For everybody's benefit or for everybody's safety। चतुर्थी तत्पुरुषः अस्ति। तदनन्तरं रोहिणी महोदय, भवती पठतु। महोदय, क्षम्यतां, पूर्वस्मिन् स्लैड् तत्र निधान नास्ति वा? निधान अस्ति वा?
निदानप्रयाणम् इत्युक्ते प्रायः प्रयाणसमये सावधानेन गन्तव्यम् इति एव किल? मन्देन आमाम् मन्दं आम् तदेव अहं वक्तुम् इच्छामि नास्ति निधान इत्यस्य अर्थः भिन्नः भवतु। दृश्यते वा मम सङ्गणकम्? आम् हा। क्षम्यताम् निदान इत्युक्ते शनैः शनैः इति। भवतु। हा। रोहिणी महोदय। नमस्ते महोदय। नमस्ते। रात्रिसमये हा। चोरभयम् अस्ति। हा। रात्रिसमये चोरात् भयम् अस्ति। चोरात् भयमस्ति उत्तमं। किमर्थं झटिति भवती चोरात् भयम् इति उक्तवती? fear of चोर thieves. आफ् इत्युक्ते षष्ठी भवेत् किल? fear from किमर्थं फ्रम् अस्ति अत्र? कोऽपि स्मरति वा? भीति भयं भीति आम् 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 उत्तमं। भीतिः भीतिः भयः एतत् Yes. सर्वं तत्र पञ्चमी विभक्तेः प्रयोगं भवति। आम् आम् चोरभयं चोरात् भयम् उत्तमं। हर्ष महोदय। अस्माभिः देशसेवा करणीया। हम्म। देशस्य सेवा षष्ठी तत् सुलभमेव। देशस्य सेवा देशसेवा षष्ठी तत्पुरुष। राजश्री महोदय। नमस्ते महोदय। नमस्ते। गुकेशः चतुरङ्गक्रीडापटुः। गुकेशः चतुरङ्गक्रीडायां चतुरङ्गक्रीडायां पटुः। एतत्तु सप्तमी तत्पुरुषस्य उदाहरणमस्ति। अत्र चैत्रमहोदय इदानीं भवती एव उत्तरं ददातु। प्रथमा तत्पुरुषं विहाय अन्यत्र किमपि पैटर्न दृश्यते वा? विग्रहवाक्यं पश्यतु। गृहगतः गृहं गतः। अत्र गृहं द्वितीयविभक्त्याम् अस्ति। पङ्केन तृतीयाविभक्त्याम् अस्ति। सिमिलर्ली सर्वेभ्यः चोरात् देशस्य चतुरङ्गक्रीडायां पञ्चमी षष्ठी सप्तमी। अतः किं वक्तुं शक्नुमः पूर्वपदस्य विषये? पूर्व they are in their respective vibhaktis महोदय। सत्यं सत्यं। पूर्वपदं सप्तसु विभक्तिषु भवितुम् अर्हति। उत्तमम्। उत्तरपदस्य विषये किम् अस्ति पैटर्न? they follow the समस्तपदं basically। किन्तु अत्र अर्धफलम् अर्धं फलस्य। अतः एव अहम् उक्तवान् प्रथमा तत्पुरुषं विहाय वदतु। प्रथमा तत्पुरुषः किञ्चित् भिन्नमस्ति। तद् विहाय अन्यत्र पश्यतु। अन्यत्र अत्र समासे गृहगतः अस्ति। विग्रहवाक्ये अपि गतः इति अस्ति। एवं न। अत्र गृहगतेन छात्रेण सह अहं संवादं करोमि इति वाक्यम् अस्ति चेत् गृहगतेन इति समस्तपदमस्ति किल? तत्र विग्रहवाक्यं किं भवति? गृहगतेन
गृहं इट्स् द सेम् पैटर्न. फर्स्ट डू द प्रथमा विभक्ति अनन्तरं तत् शब्दस्य योजनं करोतु. क्षम्यतां न अवगतं महोदय, लिटिल कन्फ्यूज्ड. अस्तु, अग्रे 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 वदामि. पैटर्न कोऽपि अन्य कोऽपि वक्तुं प्रयत्नं कर्तुम् इच्छति वा? उत्तरपदस्य पैटर्न किम् अस्ति? षष्ठे सम्बन्धे अस्ति. उत्तरपद तादृशमेव तिष्ठति महोदय साधारणतया. किं किं? Forget about the first one. Forget the first one. तादृशमेव अस्ति. तादृशम् एव इत्युक्ते कीदृशं? समासे समासे पङ्ककलुषं पङ्केन कलुषम्. उत्तरपदं कलुषं कलुषमेव अस्ति. गतः गतः एव अस्ति. Not like that. प्रथमा विभक्ति. प्रथमा विभक्ति. विशेषणरूपेण विशेषणं न, प्रथमा विभक्त्याम् अस्ति. प्रथमा विभक्ति. सी पङ्केन कलुषम् अस्ति. So you are saying this kalusham matches this kalusham, so samasta padam will follow this. Evam na pankena kalushena जलम् गच्छति इति चिन्तयतु. अत्र विग्रहवाक्यं किं भवति? कलुषं तेन. अस्तु, लेट मी डू समथिंग एल्स. पङ्ककलुषस्य वर्णः पङ्ककलुषे किं भवति? न क्रीडतु. कमलम् अस्ति. पङ्ककलुषे. How will you do the vigraha vakya? पङ्केन कलुषं. पङ्केन कलुषं तस्मिन्. तस्मिन्. So अत्र कलुषम् अस्ति, अत्र कलुषे अस्ति, right? So it is not following what is here, because in a samastapada it can be in all the vibhaktis. यथा हर्षा महोदयया उक्तम्, उत्तरपदं प्रथमा विभक्त्याम् अस्ति. गतः, कलुषं, हितं, भयं, सेवा, पटुः, एतत् सर्वं प्रथमा विभक्त्याम् अस्ति. तत्र पैटर्न अस्ति सर्वा पूर्वपदं सर्वासु विभक्तिषु भवितुमर्हति. उत्तरपदं प्रथमा विभक्त्याम् अस्ति. प्रथमा तत्पुरुषे तु उत्तरपदं षष्ठी विभक्त्यां भवति. This is the exception. मया उक्तम्. Mahodaya, in the example that you gave, Panka Kalushe, it is not in Prathama here. Jale. किं भवति? Panka Kalushe Jale Kamalam Asmi. पङ्केन कलुषं. कलुषं प्रथमा विभक्ति. See, vigraha vakyam we always write for prathama vibhakti, right? And then you add the appropriate tat shabda. That's right. Okay. There is no change in that rule. महोदय प्रश्नः. प्रथमा तत्पुरुषे अपि पूर्वपदं तु प्रथमा विभक्त्याम् एव तिष्ठति किल? सत्यम्. उत्तरपदस्य एव किञ्चित् भिन्नता अस्ति. उत्तरपदं षष्ठी विभक्त्याम् अस्ति. समास नामनि पैटर्न किमपि अस्ति वा?
Again, forget the first one. पूर्वपदं विभक्ति उत्तमं। पूर्वपदस्य यत्किमपि विभक्तिः अस्ति तदाधारेण समासस्य नाम अपि अस्ति। पङ्केन कलुषं तृतीया विभक्त्याम् अस्ति, अतः तृतीया तत्पुरुष। सर्वेभ्यः हितं सर्वेभ्यः इति चतुर्थी विभक्त्याम् अस्ति, अतः चतुर्थी विभक्तिः तत्पुरुषः। एवमेव चोरात् पंचमी, देशस्य षष्ठी, चतुरङ्गक्रीडायां सप्तमी। So Purvapadam has got the vibhakti, Uttarapadam is always in Prathama. Satyam. Except in Prathama Tatpurusha, where the Uttarapadam is in Shashti. Avagatam va sarvebhyah? Prashnaः सन्ति वा? अस्तु। तदेव अत्र लिखितमस्ति। चैत्र महोदय, भवती पठतु कृपया। तत्पुरुषे विग्रहवाक्ये उत्तरपदं सामान्यतः प्रथमा विभक्त्यां भवति, प्रथमा तत्पुरुषे तु षष्ठी विभक्त्यां भवति। सत्यं किल? वयं दृष्टवन्तः। आं महोदय, उत्तरपदं प्रथमा विभक्त्यान्तम् अस्तु। उत्तरपदं भयं, सेवा, पटुः, कलुषं, हितं, गतः, अत्र सर्वत्र प्रथमा विभक्त्यां भवति। प्रथमा तत्पुरुषे तु षष्ठी विभक्त्याम् अस्ति। अस्तु महोदय, प्रथमा तत्पुरुषे पूर्वपदं प्रथमा विभक्ति, उत्तरपदं षष्ठी विभक्ति. In षष्ठी तत्पुरुषा it is just the other way around. पूर्वपदम is षष्ठी and उत्तरपदम is प्रथमा. सत्यं सत्यं। अग्रे पठतु महोदय। पूर्वपदं सर्वासु विभक्तिषु भवितुम् अर्हति। समासानां पूर्वपदस्य विभक्तिम् आश्रित्य भवति। समासनाम पूर्वपदस्य विभक्तिम् आश्रित्य भवति। अवगतं वा? आं महोदय। प्रश्नाः सन्ति वा? You sound very doubtful. No, I guess it will take some time. I mean, अभ्यासान् करणीयम्। अस्तु। प्रथमा तत्पुरुष समासः. So तत्पुरुष समास, once we finish Bahuvrihi, all the samasas are extremely easy. The only thing with Tatpurusha Samasa is there are lots of rules. Niyamaha bahavaha santi. Tadeva kinchit, tatra eva kinchit kleshaha agacchati. Prathama Tatpurusha Samasaha. Atra Prathama Tatpurusha Samasaha व्याकरणरीत्या तस्य नाम अस्ति एकदेशी समासः। सो व्याकरणे पुस्तके एकदेशी इति एव नाम दृश्यते। प्रथमा तत्पुरुष इति लौकिकनाम अस्ति। एकदेशी इति इत्यस्य अर्थः कोऽपि जानाति वा? अर्थम् It's like Adeshah. That was Ekadeshah in Sandhi. Sandhi. Chinta nasti. This is the first time we are encountering this pada. I will explain. Tadanantaram Ram Narayan Mahodaya, Bhavan Pathatu Krupya. Purva, Apara, Adhara, Uttara, Shabdaha, Ardha Shabdaha, Cha Avaya Vivachaka Subantena Samasyate. Avaya Vivachakaha Ekavachane Bhavet.
एतत् पदं पुनः पठतु। विवाचकसुबन्तेन अवयविवाचकसुबन्तेन वाचक वाचक इति वाचक इति एकम् एतत् अस्ति, भागमस्ति। अवयवी वाचक। अवयविवाचक अवयवी वाचक इत्युक्ते किम्? अवयवपदः अव्ययपदः अव्ययं न, अवयवम् अवयवी वाचक। कोऽपि जानाति वा? लिम्स अवयवं लिम्ब अवयवम् अवयव देहस्य अवयवं सत्यं देहस्य अवयवं। So any avayavi vachaka, so anything that can be split, anything that can have parts, components, anything that can be split is avayavi vachaka padam. पूर्वभागस्य अर्थः कः? यथा पूर्व इति पदम् आगच्छति अथवा अपर इति आगच्छति अथवा अधर उत्तर, एते शब्दाः यथा आगच्छन्ति चेत् अर्थः तदपि एते शब्दाः आगच्छन्ति चेत् ये सर्वे प्रायः अवयवविषये सूचयन्ति। सत्यं सत्यं। सो यत्र कुत्रापि पूर्व अपर अधर उत्तर अर्ध एते शब्दाः पूर्वपदे सन्ति, उत्तरपदे अवयवी वाचकाः वाचकपदम् अस्ति चेत् द्वयोः समासनम् अथवा समासं प्रथमा तत्पुरुषः इति उच्यते। So why is पूर्व अपर? पूर्व इत्यस्य अर्थः कः? First or early or something. अनन्तरम् अपर Before. न पर्यायस्य पर्यायपदानि अपि सन्ति। Before. ईस्ट दिक्। अपर इत्युक्ते अनन्तरम्। अनन्तरं तदनन्तरं अन्ये पर्यायपदानि, अन्यानि पर्यायपदानि कानि? Something else other than this, it means. Other than this. पृष्ठ अन्यं पृष्ठभागे अस्ति, तदपि अपरम् इत्युच्यते। पूर्वस्य विपरीतार्थम् अपूर्व पश्चिम। पश्चिम पश्चिम। पूर्व ईस्ट इति यदि अस्ति, अपर वेस्ट। अधर then is दक्षिण। अधर दक्षिण एकः अर्थः। तदनन्तरं डाउन। डाउन। all directional padas. Directional padas. These four are directional padas. Yeah. In addition to before, after, uttara. Adhara is down. Uttara evameva. North. Up and north. And then ardha ityukte अर्धभागम्। half. Sharada Mahoday. So all of these are used typically to denote a portion of something. To the east of my house there is a mandiram. To the west of my mama gruhasya पूर्व भागे मंदिरम अस्ति, मम गृहस्य अधर भागे अपर भागे विद्यालयम् अस्ति। एवं
उत्तरभागे किमपि अस्ति, दक्षिणभागे नो चेत् अधरभागे किमपि अस्ति. So they are all used or ardha same. बालिका अर्धफलमेव खादितुं शक्तवती. So they are all used to split or divide something, right? So if I take my house and if I look at the direction, so when I'm looking at east, so I'm splitting in a way, or I'm looking only at a certain portion. Mama gruhasya purva bhage mandiram asti. So the mandiram is not in any other direction, it's only in the purva bhaga. So where there is a indication of a split, तत् एकदेशवाचक शब्दः इति उच्यते. सो एकदेशवाचक शब्दः एकदेशः इत्युक्ते भागं प्रभेदम् इत्यर्थः. अतः एव समासस्य नाम एकदेशी समासः. सो इट इंडिकेट्स ए भागं प्रभेदं. So bhagam or prabhedam of what is the next prashna. So bhagam or prabhedam of any avayavi vachaka padam, any avayavi vachaka subantam. Udaharanani pashyamaha सुलभतया अर्थम अवगन्तुं शक्नुमः. महोदय पठतु कृपया. रामनारायण महोदय. पूर्वं कायस्य पूर्वकायः. अर्थः कः? एकमेकं कुर्मः. पूर्वं कायस्य पूर्वकायः. कायः अस्ति. कायः इत्युक्ते शरीरः. शरीरं. शरीरस्य पूर्वभागं. पूर्वभागम् इत्युक्ते अत्र the first portion, the previous portion. So let's say we split at the torso or stomach or whatever. So तस्य उपरि किमपि अस्ति, तस्य पूर्वं किमपि अस्ति, पूर्वकायः. So पूर्वं कायस्य. Would it mean the right side? Right side of the body rather than, I mean, प्रायः. Because we're talking about the body, maybe the right side, left side. अत्र तु the front portion इत्यर्थः. Dakshina, there it will come Dakshinaha Vamataha. Satyam. So there is one very common image, right? Elephant head, water. This one. So tasya purva bhagam दृश्यते वा? सङ्गणकं चित्रं दृश्यते वा? पूर्वभागं जले अस्ति. पूर्वभागं जले अस्ति. पूर्वकायः. शिरोभागः. शिरोभागः. केवलं शिरोभागः इति न. तत्र तु शिरोभागः सत्यम्. अनन्तरम् अपरं गृहस्य अपरगृहम् इत्युक्ते गृहस्य पृष्ठभागे. गृहस्य पृष्ठभागे, behind the house or the back portion of the house or west side of the house. एते सर्वे. महोदय तत्र यथा अस्माकं पितॄणां यथा ते मृताः भवन्ति तदनन्तरम् अपरकार्यम् इति वदामः किल. सत्यं. तदनन्तरं कार्यस्य. सत्यम्. अपरविद्या अपि अस्ति न. अपरविद्या. अपरविद्या इत्युक्ते किम्? Paravidya is Shastriya Vidya.
Apara vidya. Apara vidya is non-shastra. Apara vidya. Beyond shastra. I think it is not shastra. The science that we study is apara vidya. एवं वा अस्तु किमस्ति रामु महोदय whatever that leads you to moksha, only paravidya. The rest are all aparavidya. अनन्तरं पठतु महोदय महोदय अपरम् इत्युक्ते किम् पृष्ठभागं वेस्ट साइड बैक साइड एते सर्वे अनन्तरम् अस्तु अधरं भवनस्य अधरभवनम् इत्युक्ते बेसमेंट तादृशं किल basement or any lower portion of the house or any building अधरं वृक्षस्य अधरवृक्षं वृक्षस्य अधरभागं the lower portion of the tree उत्तरं शालायाः उत्तरशाला तदपि तादृशमेव the latter portion of the shala अर्धं फलस्य अर्धफलम् फलस्य एकं भागमस्ति अर्धभागम् अर्धफलं सो अत्र किं दृश्यते पूर्वम् अपरम् अधरम् उत्तरम् अर्धम् एते सर्वे किमपि भागं प्रभेदम् इति सूचयति कस्य भागं वा प्रभेदं किमपि अवयववाचक शब्दस्य so anything that can be split so these are all in purple they are all avayavi vachaka so anything that can be split there is no hard and fast rule about what is an avayavi vachaka parantu प्रथमा तत्पुरुष समासे पूर्वपदं एतानि पदानि एव भवेत् पूर्व अपर अधर उत्तर अर्ध only these can be in the पूर्वपद मधुमती महोदय प्रश्न अस्ति वा उत्तरं शालायाः इति उत्तरं शालायाः इत्युक्ते भवान् latter इति or the northern portion of the shala northern portion of the shala let's say that the top portion of the shala the northern portion of the shala is it also the top okay opposite of adhara so पूर्व अपर अधर उत्तर अर्ध एते एव पूर्वपदं भवितुम् अर्हन्ति उत्तरपदं तु किमपि अवयविवाचकं पदं भवितुम् अर्हति अत्र एकः नियमः अपि अस्ति एतत् पठतु पाटलवर्णे यत्किमपि अस्ति महोदय अवयविवाचकः एकवचने भवति विवाचकः न अवयविवाचकः एकवचने भवेत् अर्थः कः तस्य इत्युक्ते कायः गृहं भवनं एते शब्दाः सर्वदा ते प्रथम एकवचने एव तिष्ठन्ति so whatever avayavivachaka pada we have used if you notice they are all in ekavachana अत्र एकः अवधेयम् अपि लिखितमस्ति मया पठतु कृपया अपरगृहाणि इति अशुद्धं यतः अवयविवाचकः एकवचने भवेत् so aparam gruhasya is correct so the avayavivachaka uttarapadam is in ekavachana parantu
अपरं गृहाणाम् इति अशुद्धम् एवं न वक्तव्यम्. सो अपरं गृहाणाम् इति अशुद्धम् अस्ति. अवगतम्? तद् समस्तपदे अपि विग्रहवाक्ये अपि एकवचने एव तिष्ठति. सत्यम्. अवगतं वा राजश्री महोदय, चैत्रा महोदय? प्रश्नाः सन्ति वा अत्र? महोदय एक्सरसाइज इफ वी डू कुर्मः. अत्र एकः अन्यः नियमः अपि अस्ति. रोहिणी महोदय, भवती पठतु कृपया. महोदय क्षम्यतां, मया गन्तव्यम्. अस्तु महोदय, धन्यवादः. रोहिणी महोदय. प्रथम तत्पुरुष समासः सर्वः अपि एकदेशवाचकः शब्दः कालवाचकेन शब्देन समस्यते. सर्वः अपि एकदेशवाचक शब्दः इत्युक्ते भागम any padam that indicates bhaga. सर्व अपि एकदेशः शब्दः कालवाचकेन शब्देन समस्यते. अपरम् अनघः अपरान्हः. अत्र पूर्वपदं किमस्ति? अपरम् एकदेशवाचकशब्दं. So this is an example of a split or a bhagam. एतत् सूचयति. उत्तरपदम् अह्नः इत्युक्ते किम्? दिनं कालवाचकपदम् अस्ति. अपराह्नः इत्युक्ते किम्? सायंकालं, second portion of the day, the second latter portion of the day. तदनन्तरं पूर्वम् अनहः पूर्वान्हः. That is प्रातःकाले something. प्रातःकालं. सायम् अनहः सायाह्नः. सायंकालं. So this also sayam is something that will split. Atra dinasya split karoti. Sayam, madhyam, ratri ityadi. Sorry, not ratri. Sayam, prataha, madhya. All those are ekadesha vachaka shabdaha because they are used to indicate a division of something. अत्र अह्नः भागं सूचयति. सायम् अह्नः, सायाह्नः. सो द इवनिंग पोर्शन ऑफ द डे. एवं सायंकालः. सत्यं. मध्यम् अह्नः, मध्याह्नः. क्रिया कर्तुं समये अपि अपरक्रिया कर्तुं करणे समये अपि प्रथमे अहनि, द्वितीये अहनि, तृतीये अहनि इति वक्तम्. अस्तु महोदय. पठतु महोदय. अर्धं रात्रेः अर्धरात्रः. It's half of the midnight.
पश्चिमं रात्रे पश्चिमरात्रे what is the earlier portion of the latter portion. latter उत्तररात्रः पूर्व portion. पश्चिमरात्रे. So the niyamah is ekadeshavachaka shabda. Pata. एकदेशवाचक शब्दः अधिकं षष्ट्यन्तक कालवाचकः. अवगतं वा? सर्वेभ्यः अवगतं वा? So what is the difference between the first rule and the second rule? Second rule, first rule, Uttarapadam is in Shashti. अत्रापि षष्ट्यामेव अस्ति. Anhaha? Oh, अच्छा. Okay. अहन् इति प्रातिपदिकम्. उत्तरपदे भेदः अस्ति. क्षम्यतां, पूर्वपदे. So the difference is when the Uttarapada is a Kalavachaka pada, then the Purvapada can be any Ekadesha Vachaka. So Paschima, we have not seen Paschima here. But here we have seen Paschima, we have seen Sayam. So Ekadesha Shabda, there are many Ekadesha Shabda. It's not just Purva, Apara, Adhara, Uttara and Ardha. You can split something in many ways, right? Paschima and Uttara, Dakshina and Uttara. So whatever way you want to split something, there are many such padas that will be used to indicate a bhagam or prabhedam. So when the Uttara padam is a Kalavachaka, you can use any such Ekadesha pada. Parantu yatra purva, apara, adhara, uttara, when it is not a Kalavachaka shabda, when the Uttara pada is not a Kalavachaka pada, then we can use only these 5 as the Purva pada. Avagatam? Yes, no, maybe. पुनरेकवारं वदतु. यत्र उत्तरपदं कालवाचकं पदमस्ति अह्नः रात्रिः इत्यादि, then you can use any. So what it is saying is when we are talking about time, so we can use any pada as the purva pada that indicates a split or division. When it is not, when the Uttarapada is not a Kalavachaka pada, then you can use only those 5 padas as the Purva pada. That is the difference. Avagatam? Abhyasan kurmah सुलभं भवति. अस्तु, नियमः अग्रे पश्यामः. प्रथमं अभ्यासान् कुर्मः. So let's do the Samastapadam later. Let's do the Vigraha Vakyam. Then it will be clear. Rajashri Mahoday. Duryodhanah Pandavebhyah Ardharajyam na dattavan. सामान्य भाषया वदतु किं तस्य अर्थः, कः अर्थः तत्र? दुर्योधनः तस्य राज्यस्य
अर्धभागं पाण्डवेभ्यः दत्तवान् न न दत्तवान् सो अर्धराज्यम् इति समस्तपदम् अस्ति तत्र किम् अर्धभागम् इति भवती उक्तवती विग्रहवाक्यरूपेण किं भवति पूर्वपदं किम् अर्धम् अर्ध उत्तरपदं राज्यं राज्य स्मरतु पूर्वपदम् उत्तरपदं प्रातिपदिकेन भवति आम् अर्ध पूर्वपदं राज्य उत्तरपदं पूर्वपदस्य का विभक्तिः प्रथमा उत्तरपदस्य षष्ठी सो विग्रहवाक्यं किं भवति अर्धं राज्यस्य एवमेव अर्धं राज्यस्य अर्धराज्यम् परन्तु महोदय अत्र लिङ्गं वदामि I want to do the udahana first and then we'll go to the linga and vachana and all the other niyamas. One second, I want to clarify this samasa. I see a lot of confused faces. We'll come for vibhakti and vachana and linga in 1 minute. Rukmini Mahodaya cannot talk. Sharada Mahodaya. Sharada Mahodaya. अस्तु चैत्र महोदय सः पूर्ववर्षे भारते अवसत् उत्तरवर्षे अन्ये देशे वर्तते पूर्ववर्षे उत्तरवर्षे I should have made it in blue पूर्ववर्षे राज्यस्य वर्षस्य पूर्वभाग the first portion of the year वर्षस्य पूर्वं वर्षस्य उत्तमं उत्तरं वर्षस्य परन्तु अत्र वर्षे अस्ति अतः तस्मिन् योजनीयम् So this is the standard rule for all samasas. So we do the vigraha vakya for prathama vibhakti tadanantaram samasta padasya vibhaktim ashritya tad shabdasya uchitam rupam yojaniyam. Chaitra Mahodaya. अधर प्रासादे रक्षक भटाः सन्ति अत्र अधर प्रासादे समस्तपदमस्ति प्रासादे इत्युक्ते पैलेस अधर सो प्रासादे प्रासादस्य Adhara bhagam or to the south of the palace. Lower portion. Adhara so prasadasya adhara bhagam va mahodaya? Satyam. Parantu atra shaili asti kila? Adhara bhagam prasadasya. Adharam. नो चेत् अधरं प्रासादस्य परन्तु अत्र का विभक्तिः तस्य सप्तमी विभक्त्याम् अस्ति अधरं प्रासादस्य तस्मिन् उत्तमं सर्वेभ्यः अवगतं वा मधुमती महोदय शिवः पार्वत्यै अधर शरीरं दत्तवान् पुनः पठतु एतत् अर्धशरीरं दत्तवान् सॉरी शिवः पार्वत्यै अर्धशरीरं दत्तवान् शरीरस्य अर्धं शरीरस्य शरीरस्य भागं
नो चेत् श- अर्धं शरीरस्य अर्धं शरीरस्य विभक्तिः का विभक्तिः चतुर्थी न न न न दिस् पदं अधर शरीरम अधर शरीरम इज द्वितीय द्वितीय विभक्ति सत्यं द्वितीया विभक्ति सो किं कर्तव्यम् अर्धं शरीरस्य शरीरस्य तम अर्धं शरीरस्य तम उत्तमम् तदनन्तरं रोहिणी महोदय मन्दिरस्य अपराङ्गणे सरोवरम् अस्ति पुनः पठतु मन्दिरस्य अपरप्राङ्गणे सरोवरम् अस्ति प्राङ्गणम् इत्युक्ते किम् अहं न जानामि प्राङ्गणम् I think is the open space कोर्ट्यार्ड् कोर्ट्यार्ड् अपरप्राङ्गणम् इत्युक्ते बैक् सैड् सत्यम् इदानीं वदतु विग्रहवाक्यम् अपरं प्राङ्गणस्य तस्मिन् उत्तमम् अपरं प्राङ्गणस्य तस्मिन् तस्मिन् भवेत् हर्ष महोदय मध्याह्नं भोजनानन्तरं निद्रां मा करोतु एतत् पदं पुनः पठतु मध्याह्नं भोजनानन्तरं निद्रां मा करोतु सो मध्याह्नं सो मध्यम अह्नः षष्ठी विभक्ति एतस्य विभक्तिः का द्वितीया विभक्ति तम मध्यम अह्नः तम उत्तमम् राजश्री महोदय सायाह्ने बालकाः उद्याने क्रीडन्ति सायम् अह्नः तस्मिन् चैत्र महोदय अर्धरात्रे सर्वं प्रशान्तं भवति अर्धरात्रे अर्धं रात्रेः तस्यां अत्र तस्मिन् अस्ति किम् अहं वदामि किमर्थम् एवम् अस्ति इति अहं वदामि परन्तु अर्धं रात्रेः सत्यम् एवं सो रात्रि रात्रि स्त्रीलिङ्गपदं न वा महोदय तत्र एव गच्छामि अहं तत्र एव गच्छामि केचन नियमाः सन्ति पठतु महोदय उत्तरपदं रात्रि शब्दः अस्ति चेत् समस्तपदे रात्रि शब्दस्य पुल्लिङ्गं भवति अस्तु उत्तरं रात्रेः उत्तररात्रः पूर्वं रात्रेः पूर्वरात्रः
सो अर्धं रात्रेः अर्धरात्रः, अतः अर्धरात्रे विल बी तस्मिन्। अस्तु महोदय। अवगतम्? आम्। Can you repeat it, Mahodaya? I didn't. तत्र पश्यतु, यत्र कुत्रापि रात्रिशब्दम् उत्तरपदे अस्ति, समस्तपदे तस्य पुल्लिङ्गरूपम् आगच्छति। सो रात्रि इज स्त्रीलिंग एव, सो रात्रेः इज आल्सो स्त्रीलिंग, षष्ठी विभक्ति एकवचनं, परन्तु यदि समस्तपदे तदागच्छति तस्य पुल्लिङ्गे परिवर्तनं भवति। सो उत्तररात्रिः न उत्तररात्रः, पूर्वरात्रिः न पूर्वरात्रः। सो this samastapadam is in pullinga. Now if that is true, अत्र किं भवति अर्धरात्रे? राजश्री महोदय। न सम्यक् न श्रूयते महोदय। So रात्रः is it? अर्धं रात्रेः किं भवति? न न श्रूयते महोदय। अर्धं रात्रः, अर्धरात्रः। इदानीं श्रूयते? इदानीं श्रूयते अर्धरात्रः। सो दिस् इज अ पुल्लिंग पदम् अर्धरात्रः। तस्य सप्तमी एकवचनरूपं किं भवति? अर्धरात्रे। रात्रे। अतः एव तस्मिन् इति योजनीयम्। अस्तु। नाट् तस्याम्। अवगतम्? अस्तु महोदय। अस्तु। एतत् एकः नियमः अस्ति। वयं द्विगुसमासे अपि रात्रिशब्दस्य एकः नियमः दृष्टवन्तः। किम् अस्ति, कोऽपि स्मरति वा? Normally what we call in our Prantiya bhasha as Navaratri. What is it called in Sanskrit? Navaratram. Navaratram. Tatra niyamah kaha? रात्रि शब्दस्य विषये नियमः कः? नपुंसकलिङ्ग। रात्रि शब्दः नपुंसकलिङ्गे परिवर्तनं भवति। नवरात्रम् इत्यस्य विग्रहवाक्यं किम्? नवानां रात्राणां। रात्राणां वा? नवानां रात्रीणां। रात्रीणाम्। अनन्तरं समाहारः। समाहारः। नवानां रात्रीणां समाहारः नवरात्रं। सो द्विगुसमासः अस्ति चेत् रात्रिशब्दस्य नपुंसकलिङ्गं भवति। अन्य समासेषु तु रात्रिशब्दस्य पुल्लिङ्गरूपं भवति। तद् एकः नियमः। लिङ्गस्य विषये कः पृष्टवान्? राजश्री महोदय, भवती पठतु। तत्पुरुष समस्तपदस्य लिङ्गम् उत्तरपदस्य लिङ्गम् अनुसृत्य भवति। यथा समस्तपदस्य लिङ्गम् उत्तरपदस्य लिङ्गम् अर्धग्रामः, अर्धशाला, अर्धराज्यम्। अस्तु महोदय। ग्राम पुल्लिङ्गं, शाला स्त्रीलिङ्गं, राज्यं नपुंसकलिङ्गम्। अतः
उत्तरपदे उत्तरपदस्य यत्किमपि लिङ्गं भवति समस्तपदस्य तदेव लिङ्गमपि भवति। रोहिणी अस्तु अस्तु रोहिणी महोदय। तत्पुरुषसमासे समस्तपदस्य वचनम् उत्तरपदस्य वचनम् अनुसृत्य भवति। कर्मणि अतीतः पुरुषः कर्मातीतः पुरुषः। एतत्तु द्वितीया तत्पुरुषस्य उदाहरणमस्ति। सो फर्गेट् अबौट् दाट्। अत्र कर्मणि अतीतः अतीत इति उत्तरपदमस्ति। अतीतः इति एकवचनम् अस्ति, अतः कर्मातीतः। कर्मातीतः द्विवचने किं भवति प्रायः? गेस् करोतु। कर्माणि अतीतः कर्मातीतौ तौ कर्मातीतौ पुरुषौ बहुवचने कर्म कर्म कर्मातीताः पुरुषाः। कर्मातीताः पुरुषाः, कर्माणि अतीताः पुरुषाः। सो लिङ्गं वचनम् उत्तरपदम् अनुसरति। अवगतम्? तृतीयः नियमः अस्ति। एतत्तु सर्वेषु समासेषु अन्वयं भवति। एतत् वयं बहुव्रीहिसमासे अपि दृष्टवन्तः। महाबलः हनुमान् युद्धं करोति किमपि। महाबलः, तस्य विग्रहवाक्यं किम्? महान् बलः। महान् बलः, परन्तु समस्तपदे किं भवति? महाबलः। महाबलः। किमर्थम्? नकारस्य लोपः भवति। नकारस्य लोपः भवति। So that rule applies to all samasas, not just bahuvrihi, all samasa, not just tatpurusha, all samasas. कोऽपि गेस् करोतु वा? राज्ञः पुत्रः। मधुमती महोदय, गेस् करोतु। राज्ञः प्रातिपदिकं किम्? राजन्। राजन्। राजपुत्रः। राजपुत्रः, उत्तमं। राजन् पुत्रः, तस्य नकारस्य लोपः भवति, राजपुत्र भवति, पुल्लिङ्गे राजपुत्रः। रामु महोदय। आत्मनः ज्ञानम् आत्मज्ञानम् आत्मज्ञानम्। आत्मनः इत्यस्य प्रातिपदिकमस्ति आत्मन्। आत्मन् आत्मज्ञान। आत्मज्ञान। चैत्र महोदय। कर्मणां त्यागः। कर्म कर्म कर्मत्यागः। कर्मत्यागः, कर्मन् इति प्रातिपदिकमस्ति, कर्मत्यागः। शारदा महोदय। अस्तु, राजश्री महोदय। नाम्नां सङ्कीर्तनं नाम सङ्कीर्तनम्। नामन् इति प्रातिपदिकं, नाम संकीर्तनं। राजश्री महोदय। धनिनः गृहं धनिगृहं। धनिगृहं, धनिन् इति प्रातिपदिकं, धनिगृहम्। अवगतं वा? प्रातिपदिकं यदि पूर्वपदस्य प्रातिपदिके नकारान्तः अस्ति, नकारं त्यक्तव्यः।
महोदय तत्र पूर्वपदं षष्ट्याम् अस्ति सर्वत्र राज्ञः आत्मनः एतत् वा is it like this? This is all Shashti Tatpurusha, Satyam. So this is not Prathama Tatpurusha. So this is a general rule for all Tatpurusha. In fact, general rule for all Samasas. So this is not related or limited to Prathama. अस्तु अस्तु महोदय पूर्वत्रापि प्रथमः नियमः द्वितीयः नियमः अपि सर्वेषु तत्पुरुषेषु उपयुज्यते। चतुर्थः नियमः अपि तत्पुरुषे सर्वत्र रात्रिशब्दस्य पुल्लिङ्गं भवति, केवलं द्विगुसमासे नपुंसकलिङ्गम् आगच्छति। अवगतम्? इदानीं समस्तपदं वदन्तु मधुमती महोदय। We are back to प्रथमा तत्पुरुष। अधरं वृक्षस्य अधरवृक्षम्। वृक्षस्य लिङ्गं किम्? वृक्षः अधरवृक्षः। अधरवृक्षः। रामु महोदय। अपरं सप्ताहस्य अपरसप्ताह। उत्तमम्। अपरसप्ताहः चैत्र महोदय। अर्धं लेखन्याः अर्ध लेखनी अर्धलेखनी। रोहिणी महोदय। उत्तरं भारतस्य उत्तरभारतम्। उत्तरभारतम्। हर्ष महोदय। मध्यं रात्रेः मध्यरात्रः। मध्यरात्रः। उत्तमम्। राजश्री महोदय। पूर्वं रात्रेः पूर्वरात्रः। पूर्वरात्रः। शारदा अभवत्। We finished this अभ्यास also. प्रश्नाः सन्ति वा? बालु महोदय अत्र पूर्वरात्रः इति, so can we say the previous night also apart from the first portion of the night? So Purvaratraha, does it mean the first portion of the night or the previous night? We cannot just by looking at Purvaratraha know the whether it is previous night or first portion of the night. Let's take something much easier. Because Ratri gets Parivartanam, let's do something that does not undergo Parivartanam. Purvam Masasya Asti. Purva Masaha. Does it mean the first portion of the month, the first half of the month, or the previous month? Katham Janimaha? Sandarbham Anusrutya That's Prayah. all. Sandarbham Anusrutya. Purvaha Masaha. Purva Masaha. Previous month. That is the Udaharanam for Karmadharaya Samasa. Purvaha Tatra Masaha Padasya Viseshanam Bhavati. Purvaha Masaha, Purva Masaha, Purvasmin Masaha. Previous month. Purvam Masasya
तत्पुरुष प्रथमा तत्पुरुष समासस्य उदाहरणमस्ति मासस्य पूर्वभागं मासस्य प्रथमभागम् अस्तु महोदय So everywhere, like you said, artham ashritya eva vigraha vakyam padasya samasta padasya artham. So it all depends on the context. अन्ये प्रश्नाः सन्ति वा? अस्तु गृहकार्यस्य विषये प्रश्नाः सन्ति. रामनारायण महोदय, I don't know if he is there or not. Oh, he is back. पृच्छतु महोदय. महोदय अधुना मम सौकर्यं नास्ति. अहं प्रयाणार्थं सिद्धः अस्मि. परन्तु तत्र पक्षमिति पदम् इतः पूर्वम् आगच्छति किल? इतः पूर्वम् आगच्छति किल? तत्र पक्षमिति पदस्य कालवाचकपदः अपि भवति. पूर्वपक्षम् इति वयं वदामः किल तर्के. तत्र तु भिन्नः भवति वा? सत्यम्. भवतु. कालवाचकेन किमपि भेदम् एकदेशः पदः उपयोक्तुं शक्नुमः. यदि कालवाचकः नास्ति चेत् पूर्व अधर उत्तर अपर अर्ध एवमेव एतानि पदानि एव उपयोक्तुं शक्नुमः. अस्तु गृहकार्यस्य विषये प्रश्नाः सन्ति चेत् तदनन्तरम् अग्रिमसप्ताहे पृच्छतु महोदय. Anybody else have doubts about today's class or Griha Karyam or anything else? Rajashri Mahodaya and Chaitra Mahodaya. Idanim Prathama Tatpurusha Samasaha Katham Asti. Sulabham eva kila. Avagacchati va? Avagatam va? Avagatam Mahodaya, parantu कुत्र संशयः? यदा गृहकार्यं कुर्मः तदानीमेव अनेकाः संशयाः आगच्छन्ति. अस्तु गृहकार्यं दास्यामि. गृहकार्यं करोतु. Chaitra Mahodaya, you also had lots of questions. Is this clear now? प्रायः महोदय. Mahodaya, one another thing, this Bahuvrihi is a Viseshyam to Anyapadam. Tatpurusha, first you told Dasharatha Putraha Ramaha. So that is a Viseshyam. Dasharatha Putra is Viseshyam to Rama. But the other examples you showed was all, nothing was a Viseshanam, sorry. So Tatpurusha, Satyam. Tatpurusha need not be a Viseshanam. In Tatpurusha, is a Prabheda called Karmadharaya. So Karmadhara is a type of Tatpurusha. There it's all Viseshana Visesha. So in Tatpurusha, it need not be Viseshana Visesha. Parantu Karmadhara Bahuvriha tu Tadeva Bhavet. Astu Mahodaya. अस्तु अन्ये प्रश्नाः न सन्ति चेत् मधुमती महोदय मङ्गलश्लोकं करोतु. तदनन्तरं चर्चां कुर्मः. सर्वे म्यूट् मध्ये भवन्तु कृपया. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्री गुरुभ्यो नमः. हरिः ॐ. धन्यवादः सर्वेभ्यः. पूर्णमादाय इस् पूर्णमदः